ಮುನಿತ್ರಯಂ ನಮಸ್ಕೃತ್ಯ ಪರಿಭಾವ್ಯ ವೈಯಾಕರಣ ಸಿದ್ಧಾಂತ ಕೌಮುದೀಯಂ ವಿರಚ್ಯತೆ. ಅಗ್ರೆ ಷಷ್ಠಿ ಸ್ಥಾನೇ ಯೋಗ ಇತಿ ಷಷ್ಠಿ ಸ್ಥಾನೇ ಯೋಗ ಇತಿ ದ್ವಿಪದಾತ್ಮಕಂ ಸೂತ್ರಂ ವರ್ತತೆ. ಷಷ್ಠಿ ಸ್ಥಾನೇ ಯೋಗ ಇತಿ ಅತ್ರ ಸೂತ್ರಸ್ಯ ಅಯಮರ್ಥಃ ಅನಿರ್ಧಾರಿತ ಸಂಬಂಧ ವಿಶೇಷ ಷಷ್ಠಿ ಸ್ಥಾನೇ ಯೋಗ ಬೋಧ್ಯ ಇತಿ. ಅತ್ರ ಸ್ಥಾನೇ ಇತಿ ವರ್ತತೆ. ಸ್ಥಾನಂ ನಾಮ ಪ್ರಸಂಗಃ ಇತಿ ಅಗ್ರೆ ವಕ್ಷ್ಯತಿ. ಸ್ಥಾನಂ ನಾಮ ಪ್ರಸಂಗಃ ಇತಿ. ಸ್ಥಾನಂಚ ಪ್ರಸಂಗಃ ಇತಿ ಸ್ಥಾನೇಂತರತಮಃ ಇತ್ಯತ್ರ ವಕ್ತಿ. ತತ್ರ ತಸ್ಮಿನ್ ವಾಚಕತೆಯ ಯೋಗಃ ಯಸ್ಯಾಹ ಸಾ ಸ್ಥಾನೇ ಯೋಗ ಇತಿ. ತತ್ರ ಸಪ್ತಮ್ಯಾಹ ನಿಪಾತನಾತ್ ಲೋಪಃ ನ ಭವತಿ. ಸಪ್ತಮ್ಯಾಹ ನಿಪಾತನಾತ್ ಅಲುಕ್ ಲೋಪಃ ನಾಸ್ತಿ. ಸ್ಥಾನೇ ಇತ್ಯತ್ರ ಸಪ್ತಮಿ ವರ್ತತೆ ಖಲು. ನಿಪಾತನಾತ್ ನಿಪಾತನಂ ನಾಮ ತಸ್ಯ ಏವಮೇವ ಉಚ್ಚಾರಣಂ ಕೃತವಂತಃ महर्षिः पाणिनिमहर्षिः. तथा च तस्य लोपः न भवति. यद्यपि समासे विभक्तेः लोपः भवति परन्तु अत्र विभक्तेः न लोपः भवति, तथैव तिष्ठति. स्थाने योगा इति. एवञ्च स्थानञ्च प्रसङ्गः. तस्मिन् वाचकतया योगः यस्याः सा स्थाने योगा इति. अथवा अन्यरीत्या वा अर्थात् स्थानेन योगः यस्याः सा इत्यपि वक्तुं शक्यते. तत्र एकारः निपातनात् एत्वं तथैव तिष्ठति इत्यर्थः. निपातनं यद्यपि षष्ठी इत्यस्ति अत्र षष्ठी इति. षष्ठी विभक्तेः अर्थाः बहवः सन्ति. एकशतं षष्ट्यर्थाः इति कथयन्ति. एकशतं षष्ट्यर्थाः इति. परन्तु एकशतं षष्ट्यर्थाः अत्र यद्यपि शब्दस्य शब्देन षष्ठीविभक्तिः यदि प्रयोगः शब्दस्य शब्देन त्रयः एव सम्बन्धाः भवन्ति. शब्दस्य शब्देन सम्बन्धः नाम त्रयः एव. कः इत्युक्ते आनन्तर्यं सामीप्यं प्रसङ्गश्च इति. आनन्तर्यं सामीप्यं प्रसङ्गः इति त्रयः एव सम्बन्धाः भवन्ति. यत्र शब्दविषयकषष्ठी भवति तत्र त्रितयमेव अर्थात् आनन्तर्यं सामीप्यं प्रसङ्गः इति एतत् त्रयः एव सम्बन्धाः भवन्ति इत्यर्थः. तथा च यत्र एतत्त्रयेषु कः सम्बन्धः इति निर्धारणं नास्ति, तत्र अन्यतम अर्थनिर्धारणार्थम् इदं सूत्रम् इति. अर्थात् यत्र निर्धारणं नास्ति आनन्तर्यसम्बन्धं वा अथवा सामीप्यसम्बन्धो वा अथवा प्रसङ्गसम्बन्धो वा इति यत्र निर्धारः नास्ति तत्र किं भवति इदं सूत्रं प्रवर्तते. तत् अर्थात् अनियमे नियमकारिणी खलु परिभाषा. तथा च इयं परिभाषा यत्र निर्धारणं नास्ति तत्रैव प्रवर्तते. अत एव व्याख्याने एवमेव उक्तवन्तः अनिर्धारितसम्बन्धविशेषा षष्ठी. केवलं षष्ठी इति सूत्रे वर्तते परन्तु तस्य अर्थः एवं वर्तते अनिर्धारितसम्बन्धविशेषा षष्ठी स्थाने योगा बोध्या इति. स्थाने योगा बोध्या इत्युक्ते स्थाने इति सप्तम्यन्तस्य योगः इति बोध्या. अस्य उदाहरणं यदि दास्यामि तर्हि स्फुटी भविष्यति. इको यणचि इति सूत्रं वर्तते. इको यणचि अस्य सूत्रस्य वृत्तिं वदतु. इकः स्थाने यण् स्यात् इति उक्तवन्तः. इकः स्थाने यण् स्यात् अचि संहितायां विषये इति.
परन्तु तत्र सूत्रे इको यणचि इत्यत्र इकः यण् अचि इत्येव वर्तते, न तु तत्र स्थाने इत्यस्ति। स्थाने इत्यस्य अभावेपि परन्तु वृत्तौ एवमेव उक्तवन्तः इकः स्थाने यण् स्यात् इति। स्थाने इति कथं लब्धम् इति प्रश्ने अनेन सूत्रेण अर्थात् अनया परिभाषया अर्थात् अनिर्धारित संबंध विशेषा षष्ठी तत्र इकः इति षष्ठी विभक्तिः वर्तते। इकः यण् स्यात् इत्युक्ते इकः कुत्र भवति यण्, इकः यण् कुत्र भवति आनन्तर्येण अर्थात् समीपे भवति वा अथवा आनन्तर्यं भवति वा अथवा प्रसंगे कुत्र भवति इति प्रश्ने तत्र नियमनं करोति इदं सूत्रम् अनिर्धारित संबंध विशेषा षष्ठी स्थाने योगाबोध्या इति। स्थाने अर्थात इकः स्थाने यण् भवति इत्यर्थः। अर्थात इक् गच्छति यण् आयाति इत्यर्थः। इक् गच्छति यण् आयाति इत्यभिप्रायः। तथा च इकः स्थाने यण् स्यात् इत्युक्ते इकः स्थाने अर्थात् स्थाने नाम इक् गच्छति अनन्तरं यण् आयाति अर्थात् इकः स्थाने यणः उच्चारणं कर्तव्यम् इत्यर्थः। एवञ्च अयम् अभिप्रायः सम्यक् ज्ञातः वा? भवतु। अनन्तरम् इदानीं प्रश्नः तत्र भोः यद्यपि भवन्तः एवम् उक्तवन्तः अनिर्धारित संबंध विशेषा षष्ठी स्थाने योगाबोध्या इति। अनिर्धारित संबंध इति कुतः व्याख्यानं किमर्थं व्याख्यानं क्रियते मास्तु इति चेत् तर्हि निर्धारित संबंध विशेषा षष्ठी अपि स्थाने योगाबोध्या इति स्यात्। एवं सति किं स्यात् ऊदुपदायाः गोहः इति सूत्रं वर्तते। ऊदुपदायाः गोहः इति सूत्रम्। ऊदुपदायाः गोहः इत्यत्र उपदायाः ऊकारः आगच्छति इति वक्ति। गोहः इत्यस्ति ऊत् उपदायाः गोहः, गोहः उपदायाः ऊत् आगच्छति इति वक्ति। तत्र उपदायाः इति यद्यपि उपदा नाम पूर्ववर्णः अर्थात अन्त्यात् पूर्ववर्णः उपदा भवति, तथा च अन्त्यात् पूर्ववर्णः उपदा भवति इति तत्र अवयवषष्ठी इति निर्धारितः वर्तते। अस्य अवयवषष्ठीत्वं निर्धारितं वर्तते। तथा च यत्र अवयवषष्ठीत्वं निर्धारितं वर्तते तत्रापि स्थाने योगाबोध्या इति स्यात्। अर्थात् तत्रापि स्थाने इति अर्थात् गोहः स्थाने उपदायाः गोहः स्थाने ऊत् स्यात् इति। तथा च गोहः स्थाने ऊत् स्यात् इत्युक्ते गोहः इति गच्छति अनन्तरं ऊत् आयाति। एवं अनिष्टरूपं सञ्जायेत, अनिष्टरूपं भवेत्। अतः तन्निवारणार्थम् अत्र अनिर्धारित संबंध विशेषा षष्ठी इति बोध्यते। अनिर्धारित इत्युक्ते अनिर्धारित अर्थात इदानीं तत्र अवयवषष्ठी इति निर्धारितं वर्तते, तथा च तत्र इयं परिभाषा न प्रवर्तते। एवञ्च तत्र सर्वस्यापि स्थाने अर्थात गोहः स्थाने ऊत् स्यात् इति आपत्तिः नास्ति। अतः अनिर्धारित संबंध विशेषा षष्ठी स्थाने योगाबोध्या इत्यभिप्रायः। अत्र यद्यपि लोके स्थानशब्दः आधारवाची इति लोके प्रसिद्धः। स्थानशब्दः आधारवाची। इदानीं भवान् आगच्छति, भवान् किं करोति, उपविश इत्युक्ते कटस्य उपरि भवान् उपविशति। कटस्य उपरि भवान् उपविशति चेत् अहं वदामि कटस्य स्थाने उपविशतु इति। कटस्य स्थाने इत्युक्ते कटः किं भवति, कटः तत्र अधिकरणं भवति, अधिकरणं भवति। यदि भवान् चेर् भवति चेत् तत्र चेर् स्थाने उपविशतु इत्युक्ते चेर् भवतः उपवेशनस्य भवतः अधिकरणं भवति। तथा च एवमेव स्थानं नाम तथैव खलु एवमेव वदामः वयं विष्णोः स्थानं वैकुण्ठः, शिवस्य स्थानं
कैलासः इति वदामः। शिवस्य स्थानम् इत्युक्ते कः अर्थः? शिवः कैलासे उपविशति, कैलासः शिवस्य अधिकरणम् इत्यभिप्रायः। एवमेव विष्णोः स्थानं वैकुण्ठः इत्युक्ते स्थानम् इत्यस्य कः अर्थः? अधिकरणमित्येव। विष्णोः अधिकरणं भवति वैकुण्ठः इत्येव खलु अभिप्रायः। तथा च अधिकरणम् इत्यर्थः सर्वत्रापि लोके प्रसिद्धः वर्तते, परन्तु भवन्तः अत्र किं वदन्ति? प्रसङ्गः इति, स्थानञ्च प्रसङ्गः इति वदन्ति। तत् कथम् इति चेत् सत्यं, यद्यपि लोके अधिकरणः इत्यर्थः प्रसिद्धः वर्तते, अथापि अस्मिन् शास्त्रे, व्याकरणशास्त्रे प्रसङ्गः इत्यपि अर्थः विद्यते, इत्यपि अर्थः। अर्थात् इदानीं उदाहरणार्थं यागप्रक्रिये कश्चन यागः वर्तते, आभिचारिकयागः इति, आभिचारक इष्टिः इति वदन्ति। आभिचारिक इष्टिः नाम अस्माकं कन्नडभाषायां मायामाट इति वदन्ति। किमपि क्षुद्रदेवता आराधनं भवति, तत्र आभिचारिक इष्टिः भवति। तादृश आभिचारिक इष्टौ किं करोति? तत्र दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इति वदन्ति। दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इत्यस्य अयम् अभिप्रायः। दर्भाणां स्थाने शरैः, शरः नाम बालतृणम् इत्यर्थः, बालतृणं। दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इत्युक्ते दर्भान् त्यक्त्वा तत्स्थाने शरैः, बालतृणैः अलङ्करणं कर्तव्यम् इत्यर्थः। एवमेव तत्र प्रसङ्गः नाम तत्र दर्भाः गच्छन्ति, तत्स्थाने किम् आयाति? बालतृणानि आयान्ति। तथा च तत्र अधिकरणार्थकत्वं नास्ति। यदि अधिकरणार्थकत्वं स्वीकुर्मः तर्हि किं स्यात्? इकः स्थाने यण् स्यादित्युक्ते इक्वर्णाः तथैव भवन्ति। सुधी उपास्यः इत्यत्र इक् भवति, ईकारः, तदुपरि एव यकारः आयाति चेत् तत्र उच्चारणमेव क्लेशाय भवति। अर्थात् इक्वर्णः न गच्छति, तथैव तिष्ठति। अतः तत्र समस्या स्यात्। तन्निवारणार्थम् अत्र वेदादिषु यथा दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इति उक्ते, दर्भाणां प्रसङ्गे इति यथा व्याख्यानं कुर्मः, तथा अत्रापि स्थाने इत्यस्य प्रसङ्गे इति, अर्थात् इकः प्रसङ्गे यण् स्यात् इत्युक्ते इकारस्थाने यण् वाक्, अर्थात् इकारं त्यक्त्वा, इण् त्यक्त्वा इक्वर्णान् त्यक्त्वा तस्मिन् स्थाने यण् वर्णानाम् उच्चारणं कर्तव्यम् इत्यभिप्रायः भवति इति। एवम् अवगतं वा? यदि प्रश्नाः वर्तन्ते चेत् पृच्छन्तु। भवतु। अनन्तरं सूत्रमपि व्याख्यानसूत्रं वर्तते, तद् श्वः पाठयामि। भवतु। अध्यालम्। व्यासाय भवनाशाय शेषागुणराशये शुद्ध्याय शुद्धविद्यावन्ताय चतुर्मनः स्वाध्याय शुश्रूषाय